श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठां ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादरम्। श्रीविघ्नेश्वराय नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीपति धीनावमित्यवतु श्रीसरस्वती नमः। ओम सुमुखश्रीकरन्दश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाथो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः। द्वादशी तानि नामानि यः पठेष्यादपि विद्यारम्भे विवाहेश प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे। ओम स्वस्ति श्री कृष्ण कृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनशकवर्षे बौद्धावतारे अस्मिन् वर्तमाने नव्यावहारिके प्रभवारिषष्ठिसंवत्सराणां मध्ये क्रोधिनावसरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे कृष्णपक्षे अद्य चतुर्थ्यायां तिथौ वासरस्तु भार्गवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायां एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादयोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्म विशेषं प्राप्तवतोः अद्य दिने सेवाकृतॄणां नरेन्द्रनाभयस्य हस्तानक्षत्रेजातस्य नागराजनाभयस्य चित्तानक्षत्रेजातस्य नागेन्द्रगौडनाभयस्य अनुराधानक्षत्रेजातस्य श्रीजन्कुमारनाभयस्य श्रवणानक्षत्रेजातस्य वरलक्ष्मीनाम्न्याः रोहिणीनक्षत्रेजातायाः लक्ष्मीमहेश उडुपनाभयस्य मृगशिरानक्षत्रेजातस्य शारदानाम्न्याः रोहिणीनक्षत्रेजातायाः चिन्नानाम्न्याः श्रवणानक्षत्रेजातायाः प्रेमकुमारनाभयस्य स्वातिनक्षत्रेजातस्य नागमणीनाम्न्याः अनुराधानक्षत्रेजातायाः चिरञ्जीविनाभयस्य शून्यनक्षत्रेजातस्य अनिलकुमार पूजारीनाभयस्य पुनर्वसोनक्षत्रेजातस्य यशोदानारायण कड़वाडकर्नामधेयस्य मूलानक्षत्रेजातस्य विष्णुकुमारनामधेयस्य आर्द्रानक्षत्रेजातस्य गौतमनामधेयस्य धनिष्ठानक्षत्रेजातस्य रोहित कुमार कुंटारनामधेयस्य स्वातिनक्षत्रेजातस्य मंजुनाथनामधेयस्य मूलानक्षत्रेजातस्य अपूर्वानाम्न्याः वघानक्षत्रेजातायाः ऋतुगौडनामधेयस्य भरणीनक्षत्रेजातस्य रूपश्रीनाम्न्याः आर्द्रानक्षत्रेजातायाः चंद्रशेखरजीनामधेयस्य शतविशानक्षत्रेजातस्य नागश्रीनाम्न्याः पुराभद्रानक्षत्रेजातायाः सुनील चंद्रशेखर चौहाननामधेयस्य शतभिषानक्षत्रेजातस्य रूपेशनामधेयस्य स्वातिनक्षत्रेजातस्य कुमारनामधेयस्य आर्द्रानक्षत्रेजातस्य सुरक्षानाम्न्याः शतभिषानक्षत्रेजातायाः किशोरकुमारनामधेयस्य मृगशिरानक्षत्रेजातस्य सुरेशनामधेयस्य शतभिषानक्षत्रेजातस्य मंजुनाथनामधेयस्य आश्लेषानक्षत्रेजातस्य मधुनाम्न्याः मघानक्षत्रेजातायाः प्रवीण सुरेश यादवाडनामधेयस्य चित्तानक्षत्रेजातस्य चेतननामधेयस्य सुनीलनक्षत्रेजातस्य मधुनाम्न्याः मघानक्षत्रेजातायाः किंपराजनामधेयस्य सुनीलनक्षत्रेजातस्य महेश रामनायकनामधेयस्य पुराषाढानक्षत्रेजातस्य कोट्रेशनामधेयस्य मूलानक्षत्रेजातस्य रेणुकादेवीनाम्न्याः श्रवणानक्षत्रेजातायाः नञ्जुण्णस्वामिनामधेयस्य रोहिणीनक्षत्रेजातस्य चन्दन्नामधेयस्य रेवतीनक्षत्रेजातस्य रम्यानाम्न्याः चित्तानक्षत्रेजातायाः यशोदानाम्न्याः ज्येष्ठानक्षत्रेजातायाः महेशकुमारनामधेयस्य श्रवणानक्षत्रेजातस्य कुमारस्वामी आर्द्रानक्षत्रे मिथुनराशौजातस्य किरण गिड्डप्प गोल्नाभयस्य उत्तराभाद्रानक्षत्रेजातस्य किरण मंजुनाथनाभयस्य मंजुगौडनाभयस्य आर्द्रानक्षत्रेजातस्य प्रफुल्लचंद्रनाभयस्य चित्तानक्षत्रेजातस्य भुवनेशनाभयस्य पूर्वाषाढानक्षत्रेजातस्य आशालतानाम्न्याः रोहिणीनक्षत्रेजातायाः राजेशनाभयस्य स्वातिनक्षत्रेजातस्य मोहननाभयस्य आर्द्रानक्षत्रेजातस्य मंजुनाथनाभयस्य ज्येष्ठानक्षत्रेजातस्य पूर्णिमानाम्न्याः भरणीनक्षत्रेजातायाः धनु यादवनामधेयस्य मूलानक्षत्रेजातस्य मालतेशनामधेयस्य रेवतीनक्षत्रेजातस्य राधिका भार्गवीनाम्न्याः पूर्वाषाढानक्षत्रेजातायाः शिवकुमारनामधेयस्य प्रदीपनामधेयस्य श्रवणानक्षत्रेजातस्य
यादव कोड्कणि नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य सुहास नामधेयस्य शतभिषा नक्षत्रे जातस्य मोहन कुमार नामधेयस्य भूरा फल्गुनी नक्षत्रे जातस्य तिम्मेगौड नामधेयस्य स्वाति नक्षत्रे जातस्य कृष्णमूर्ति नामधेयस्य मृगशिरा नक्षत्रे जातस्य चन्नवीरम्म अंदप्प अक्किनामधेयस्य रेवती नक्षत्रे जातस्य श्यामण्ण नामधेयस्य श्रवणा नक्षत्रे जातस्य चंद्र नामधेयस्य रेवती नक्षत्रे जातस्य सुचित्रा नाम याः अश्विनी नक्षत्रे जाता याः अनुपमा नाम याः शतभिषा नक्षत्रे जाता याः शिवण्ण नामधेयस्य विशाखा नक्षत्रे जातस्य पूजा नाम याः हस्ता नक्षत्रे जाता याः रक्षिता मुखवास नामधेयस्य हस्ता नक्षत्रे जाता याः पाण्डुरंग प्रभु नामधेयस्य मघा नक्षत्रे जातस्य शशिकला नाम याः हस्ता नक्षत्रे जाता याः उषा देवी नाम्याः रोहिणी नक्षत्रे जाता याः अजय नामधेयस्य अश्विनी नक्षत्रे जातस्य श्रीनाथ नामधेयस्य श्रवणा नक्षत्रे जातस्य सीपी हर्षिता नाम्याः पुनर्वसो नक्षत्रे जाता याः पवन नामधेयस्य मघा नक्षत्रे जातस्य श्रीलक्ष्मी नाम्याः उत्तराभाद्रा नक्षत्रे जाता याः चैत्रा नाम्याः अश्विनी नक्षत्रे जाता याः मंजुनाथ नामधेयस्य मघा नक्षत्रे जातस्य चेहुल चन्नप्प नामधेयस्य रेवती नक्षत्रे जातस्य सुरेश नामधेयस्य अनुराधा नक्षत्रे जातस्य सदानंद कुमार नामधेयस्य दृष्टा नक्षत्रे जातस्य संगय्य सारंगमठ नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य जगदीश नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य सविता राजू पूजारी नामधेयस्य मृगशिरा नक्षत्रे जातस्य आनंद बी नामधेयस्य भरणी नक्षत्रे जातस्य वर्षाणां याः उत्तराषाढ़ नक्षत्रे जाता याः गोविंदराज नामधेयस्य शतभिषा नक्षत्रे जातस्य महेश नामधेयस्य मघा नक्षत्रे जातस्य सिंधु नाम्याः शतभिषा नक्षत्रे जाता याः शांतलक्ष्मी नाम्याः उत्तराषाढ़ नक्षत्रे जाता याः दिलीप कुमार नायडू नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य अनुराधा बाजी नाम्याः अनुराधा नक्षत्रे जाता याः सावित्री किरगिमठ नामधेयस्य रोहिणी नक्षत्रे जाता याः शिवशांति नामधेयस्य धनिष्ठा नक्षत्रे जातस्य प्रसाद कुमार नामधेयस्य चित्ता नक्षत्रे जातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रे जातस्य हर्षा नाम्याः वृषा नक्षत्रे जाता याः गंगाधर नामधेयस्य धनिष्ठा नक्षत्रे जातस्य उमाशंकर नामधेयस्य कृत्तिका नक्षत्रे जातस्य गोपालकृष्ण उडुप नामधेयस्य स्वाति नक्षत्रे जातस्य सुचेन्द्र राजानंद पूजारी नामधेयस्य भरणी नक्षत्रे जातस्य रवि दुड्डमणि नामधेयस्य चित्ता नक्षत्रे जातस्य सत्यनारायण नामधेयस्य पुनर्वसो नक्षत्रे जातस्य श्रीरामरेड्डी पेट्लूर नामधेयस्य चित्ता नक्षत्रे जातस्य सुमंगला नाम्याः रेवती नक्षत्रे जाता याः रुद्रेश नामधेयस्य अश्विनी नक्षत्रे जातस्य हरीश नामधेयस्य मघा नक्षत्रे जातस्य भरत नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य योगेश नामधेयस्य मूला नक्षत्रे जातस्य प्रवीण कुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य अश्वत्थ नामधेयस्य मूला नक्षत्रे जातस्य विद्या नाम्याः अश्विनी नक्षत्रे जाता याः मोहन नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य वेदब्रह्म श्री आनंद शर्मणः पूर्वा फल्गुनी नक्षत्रे जातस्य स्वप्निल मंगनूर नामधेयस्य अनुराधा नक्षत्रे जातस्य सौंदर्या विनोद नामधेयस्य चित्ता नक्षत्रे जातस्य अश्मिता नाम्याः पूर्वाषाढ़ नक्षत्रे जाता याः उमेश नामधेयस्य रेवती नक्षत्रे जातस्य दयानंद नामधेयस्य श्लेषा नक्षत्रे जातस्य विश्वनाथाचार्य नामधेयस्य रोहिणी नक्षत्रे जातस्य दर्शन नामधेयस्य पूर्वाषाढ़ नक्षत्रे जातस्य गणेश नाडिग नामधेयस्य रामलिंग चौली नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य श्यामरेड्डी वासप्पन्यामति नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य दिलीप नामधेयस्य वृषा नक्षत्रे जातस्य सुरेशनी नामधेयस्य अश्विनी नक्षत्रे जातस्य धनुष कुमार नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य सोमशेखर नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य आनंद दीक्षित नामधेयस्य कृतिका नक्षत्रे जातस्य सोमशेखर नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य विजय कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य रवीन्द्र भारती भुर्गी नाम्याः भरणी नक्षत्रे जाता याः योगेश नामधेयस्य पूर्वाषाढ़ नक्षत्रे जातस्य संदीप कुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य मोहनदास नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य अनुषा नाम्याः कृतिका नक्षत्रे जाता याः चैतन्य नामधेयस्य नक्षत्रे जातस्य लक्ष्मी देवी चंद्रशेखर नामधेयस्य अश्विनी नक्षत्रे जातस्य निर्मला नाम्याः अश्विनी नक्षत्रे जाता याः रविशंकर नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य शिवकुमार आरसी नामधेयस्य श्रवणा नक्षत्रे जातस्य हरीश नामधेयस्य शतभिषा नक्षत्रे जातस्य सिंधु कश्यप नामधेयस्य नाम्न्याः पूर्वाषाढ़ नक्षत्रे जाता याः ज्योति कीर्तिकुमार नाम्न्याः उत्तराषाढ़ नक्षत्रे जाता याः कुमारस्वामी हिरेमठ नामधेयस्य अश्विनी नक्षत्रे जातस्य काव्या नाम्न्याः मृगशिरा नक्षत्रे जाता याः रक्षित नामधेयस्य मघा नक्षत्रे जातस्य महादे गौड नामधेयस्य अश्विनी नक्षत्रे जातस्य पूजा श्री नाम्न्याः हस्ता नक्षत्रे जाता याः भरत सी नामधेयस्य धनिष्ठा नक्षत्रे जातस्य विनय शनि नामधेयस्य शतभिषा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य विशाखा नक्षत्रे जातस्य संदीप नालवार नामधेयस्य विशाखा नक्षत्रे जातस्य संतोष वरंग नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य हर्षित नामधेयस्य पुनर्वसो नक्षत्रे जातस्य रोहित नामधेयस्य रोहिणी नक्षत्रे जातस्य सदानंद राव नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य
सन्तोष्यन् यस्नामधेयस्य शतभिषानकृतेजातस्य वेदितानाम्याः मृषरानकृतेजाताजाः सुप्रीतानाम्याः धनिष्ठानकृतेजाताजाः रवि नामधेयस्य मूलानकृतेजातस्य दोड्डतिप्पे स्वामिनामधेयस्य उत्तराभाद्रानकृतेजातस्य पुष्पानाम्याः स्थानकृतेजाताजाः देवराजनामधेयस्य रेवतीनकृतेजातस्य महेश नामधेयस्य मघानकृतेजातस्य मञ्जुनाथनामधेयस्य मघानकृतेजातस्य शिवानन्दनामधेयस्य आर्द्रानकृतेजातस्य बसवराजनामधेयस्य मूलानकृतेजातस्य नटराजनामधेयस्य उत्तराभाद्रानकृतेजातस्य प्रवीणनामधेयस्य चित्तानकृतेजातस्य मञ्जुनाथबाबुनायकनामधेयस्य भरणीनकृतेजातस्य द्वाङ्गी हर्षवर्धन्नामधेयस्य आर्द्रानकृतेजातस्य त्रिवेणीनाम्याः विशाखानकृतेजातायाः मल्लिकार्जुनामधेयस्य भरणीनकृतेजातस्य सुदर्शन्नामधेयस्य पूर्वाफल्गुनीनक्षत्रेजातस्य सुनील बलिगेर्नामधेयस्य रोहिणीनक्षत्रेजातस्य रेणुकुमारनामधेयस्य स्वाधीनक्षत्रेजातस्य तिप्पण्ण विशाखानक्षत्रेजातस्य बसवलिङ्गनिमूर्तिनामधेयस्य उत्तराषाढानक्षत्रेजातस्य नरसिंहहेगडनामधेयस्य उत्तराभाद्रानक्षत्रेजातस्य मंजुनाथ बैसी नामधेयस्य मघानक्षत्रेजातस्य तेजेश नामधेयस्य विशाखानक्षत्रेजातस्य अविनाश नुलेश नामधेयस्य ज्येष्ठानक्षत्रेजातस्य तिम्मेगौड नामधेयस्य स्वाधीनक्षत्रेजातस्य मनोज कुमार नामधेयस्य श्रीनक्षत्रेजातस्य हेमंत नामधेयस्य अश्लेषानक्षत्रेजातस्य दानेश्वरी मल्लेगट्टि नामधेयस्य उत्तराभाद्रानक्षत्रेजातस्य शिवकुमार नामधेयस्य ज्येष्ठानक्षत्रेजातस्य जयंत नामधेयस्य उत्तराषाढानक्षत्रेजातस्य यशस्विनी नाम्याः विशाखानक्षत्रेजातायाः गिरीशाचार नामधेयस्य धनिष्ठानक्षत्रेजाताजातस्य जयश्री नाम्याः प्रणीनक्षत्रेजातायाः अरुण भागवत नामधेयस्य आर्द्रानक्षत्रेजातस्य नित्यानंदिनी नाम्याः अनुराधानक्षत्रेजातायाः किरण नामधेयस्य मृषरानक्षत्रेजातस्य आकाश नामधेयस्य श्लेषानक्षत्रेजातस्य प्रज्वल नामधेयस्य स्थानक्षत्रेजातस्य राधिका कवन नामधेयस्य नाम्याः स्वाधीनक्षत्रेजातायाः महेश पाटील नामधेयस्य मघानक्षत्रेजातस्य कविता नाम्याः स्थानक्षत्रेजातायाः दीपो नाम्याः मघानक्षत्रेजातायाः अविनाश नामधेयस्य पूर्वाभाद्रानक्षत्रेजातस्य कीर्तना नाम्याः पुनरसोनक्षत्रेजातायाः यतीश नामधेयस्य मूलानक्षत्रेजातस्य मीना नाम्याः मघानक्षत्रेजातायाः सागर नामधेयस्य शतभिषानक्षत्रेजातस्य धनिका गौडनामधेयस्य पुराषाढानक्षत्रेजातस्य मणिकंठ आर नामधेयस्य मघानक्षत्रेजातस्य हेमंत कुमार नामधेयस्य पुष्यानक्षत्रेजातस्य योगेंद्र शंकर नायक नामधेयस्य मूलानक्षत्रेजातस्य वेंकटरमण नामधेयस्य आर्द्रानक्षत्रेजातस्य नवीन नामधेयस्य अनुराधानक्षत्रेजातस्य नारायण नामधेयस्य अनुराधानक्षत्रेजातस्य लावण्या नाम्याः श्रीनक्षत्रेजातायाः वियांश आर्यन नामधेयस्य मघानक्षत्रेजातस्य शालो नाम्याः श्रवणानक्षत्रेजातायाः ज्योति वर्णेकर नामधेयस्य मघानक्षत्रेजातस्य प्रमीळा नाम्याः श्रवणानक्षत्रेजातायाः लक्ष्मण नामधेयस्य श्रीनक्षत्रेजातस्य नागराज नामधेयस्य मृषरानक्षत्रेजातस्य मधुश्री नाम्याः मघानक्षत्रेजातायाः रोहित कुमार नामधेयस्य प्रणीनक्षत्रेजातस्य मंजुनाथ नामधेयस्य मघानक्षत्रेजातस्य हेमलता नाम्याः पुष्यानक्षत्रेजातायाः विजय कुमार नामधेयस्य रोहिणीनक्षत्रेजातस्य नागमणि नाम्याः अनुराधानक्षत्रेजातायाः मंजू डी नामधेयस्य मघानक्षत्रेजातस्य रवीन्द्र नामधेयस्य अनुराधानक्षत्रेजातस्य चेतन नामधेयस्य श्रीनक्षत्रेजातस्य बसवराज रट्टिहल्लि नामधेयस्य स्वाधीनक्षत्रेजातस्य श्रीकांत नामधेयस्य स्थानक्षत्रेजातस्य शिवकुमार नामधेयस्य विशाखानक्षत्रेजातस्य संतोष सखा राम कोण नामधेयस्य मूलानक्षत्रेजातस्य गणेश नामधेयस्य अश्विनीनक्षत्रेजातस्य तेजस कुमार नामधेयस्य विशाखानक्षत्रेजातस्य चंदबसव नामधेयस्य रेवतीनक्षत्रेजातस्य राजशेखर नामधेयस्य चित्तानक्षत्रेजातस्य करुणाकर नामधेयस्य पुनसोनक्षत्रेजातस्य नागेश नामधेयस्य श्लेषानक्षत्रेजातस्य पुनीत नामधेयस्य मृषरानक्षत्रेजातस्य विजुसोनर नामधेयस्य भरणीनक्षत्रेजातस्य राकी गुराप्लर नामधेयस्य ज्येष्ठानक्षत्रेजातस्य किशोर नामधेयस्य पुनसोनक्षत्रेजातस्य प्रकाश नामधेयस्य उत्तराषाढानक्षत्रेजातस्य प्रकाश नामधेयस्य श्रवणानक्षत्रेजातस्य वेंकटरमण चित्तानक्षत्रेजातस्य धनंजय नामधेयस्य रेवतीनक्षत्रेजातस्य अभिषेक विनोद हुलेकल नामधेयस्य विशाखानक्षत्रेजातस्य रोहित नामधेयस्य प्रणीनक्षत्रेजातस्य हेमंतमणि नामधेयस्य रेवतीनक्षत्रेजातस्य धनलक्ष्मी नाम्याः पूराषाढानक्षत्रेजातायाः समर्थगौड नामधेयस्य शतभिषानक्षत्रेजातस्य मदन नामधेयस्य मघानक्षत्रेजातस्य राणी एचबी नामधेयस्य चित्तानक्षत्रेजातस्य मंजुनाथ कट्टगेरि नामधेयस्य रोहिणीनक्षत्रेजातस्य संतोष नामधेयस्य आर्द्रानक्षत्रेजातस्य नंदन सूर्य नामधेयस्य अनुराधानक्षत्रेजातस्य उत्तम कुमार नामधेयस्य रोहिणीनक्षत्रेजातस्य उद्भव नवीन नामधेयस्य कृतिकानक्षत्रेजातस्य पीयूष नामधेयस्य उत्तराषाढानक्षत्रेजातस्य संजय नामधेयस्य श्रीनक्षत्रेजातस्य रवि नामधेयस्य स्वाधीनक्षत्रेजातस्य अडिवेश महाजानट्टि नामधेयस्य श्रीनक्षत्रेजातस्य श्रीधर स्वामी नामधेयस्य उत्तराभाद्रानक्षत्रेजातस्य
बसवनगौडनामधेयस्य निष्ठानकृतेजातस्य वेङ्कटेश नामधेयस्य वृषरानकृतेजातस्य शिवाजीकोटिनामधेयस्य भरणीनकृतेजातस्य शुभातोंस्नामधेयस्य मूलानकृतेजातस्य जयलक्ष्मीनां याः रुद्रानकृतेजातस्य जाताजाः उदयनामधेयस्य शतविशानकृतेजातस्य सुरक्षानाम्न्याः पुष्यानकृतेजाताजाः सदाशिव जन्पाटीलनामधेयस्य मधु नाम्न्याः मघानकृतेजातायाः जनार्दनपिलोर्नामधेयस्य विशाखानकृतेजातस्य लिङ्गराजनामधेयस्य धरणीनकृतेजातस्य अरुण्जीनामधेयस्य रोहिणीनकृतेजातस्य शरणप्प बसवनिप्प अंगडिनामधेयस्य उत्तराफल्गुनीनकृतेजातस्य सिद्धमूर्तिनामधेयस्य शतविधानकृतेजातस्य श्रावणीनाम्न्याः श्रवणानकृतेजातस्य जाताजाः विनाशनामधेयस्य मूलानकृतेजातस्य वीणाकुमारीनाम्न्याः रोहिणीनकृतेजाताजाः रघुनाथनामधेयस्य चित्तानकृतेजातस्य प्रमोदनामधेयस्य उत्तराषाढानकृतेजातस्य सरस्वती कुरुबनहल्लिनाम्न्याः शतविधानकृतेजाताजाः चरणनामधेयस्य रेवतीनकृतेजातस्य राणीनाम्न्याः चित्तानकृतेजाताजाः आरौ राजू नामधेयस्य अभराजुनामधेयस्य वृषरानकृतेजातस्य लगमय्य शिवमूर्तायनामधेयस्य श्रीमठनामधेयस्य आश्लेषानकृतेजातस्य दयानन्दकुमार नामधेयस्य आश्लेषानकृतेजातस्य चन्द्रशेखरनामधेयस्य रेवतीनकृतेजातस्य शङ्करनामधेयस्य प्रणयनकृतेजातस्य चन्द्रशेखर संसदनामधेयस्य रेवतीनकृतेजातस्य मञ्जुनाथनामधेयस्य शतविशानकृतेजातस्य चेतन नामधेयस्य विशाखानकृतेजातस्य विजयकुमार बसवराजमास्तिनामधेयस्य श्रवणानकृतेजातस्य रोहिणी नाम्न्याः श्रीनकृतेजाताजाः लोकेश नामधेयस्य बलधीनकृतेजातस्य सदाशिव नामधेयस्य स्वातीनकृतेजातस्य लक्ष्मी हिरणकुमार मोक्षित नामधेयस्य मघानकृतेजातस्य अभिषेक नामधेयस्य श्रीनकृतेजातस्य मंजू नाशिपुटिनामधेयस्य मूलानकृतेजातस्य शोभाकृष्णनाम्न्याः श्रवणानकृतेजाताजाः बालचन्द्रनामधेयस्य हस्तानकृतेजातस्य भुवनानां याः पूर्वाषाढानकृतेजाताजाः सतीशनामधेयस्य शतविशानकृतेजातस्य सुकन्यानां याः शतविशानकृतेजाताजाः राघवेन्द्रमहालनामधेयस्य रुद्रानकृतेजातस्य विद्याविकासनामधेयस्य रोहिणीनकृतेजातस्य अरुणकुमारनामधेयस्य रोहिणीनकृतेजातस्य सिद्धजनामधेयस्य उत्तराफल्गुनीनकृतेजातस्य जगदीशनामधेयस्य उत्तराभाद्रानकृतेजातस्य नन्दिनीनां याः विशाखानकृतेजाताजाः जीवनकुमारनामधेयस्य उत्तराषाढानकृतेजातस्य शंकर शिव भोविनामधेयस्य श्रवणानकृतेजातस्य राजेश नामधेयस्य मूलानकृतेजातस्य प्रवीण नामधेयस्य श्रीनकृतेजातस्य किरण राव नामधेयस्य मघानकृतेजातस्य जगदीश कलसूर नामधेयस्य आर्द्रानकृतेजातस्य सिद्धेश नामधेयस्य शतविशानकृतेजातस्य किरण आर नामधेयस्य मूलानकृतेजातस्य वीरेश नामधेयस्य रोहिणीनकृतेजातस्य मानस ध्वजारनामधेयस्य आश्लेषानकृतेजातस्य रुद्रेश नामधेयस्य स्वाधीनकृतेजातस्य नन्दीशप्नामधेयस्य अनुराधानकृतेजातस्य यशवन्तनामधेयस्य श्रीनकृतेजातस्य नागवज्रनामधेयस्य पुष्यानकृतेजातस्य अरविन्दकुमारनामधेयस्य रुद्रानकृतेजातस्य प्रतीक्षानाम्न्याः उत्तराफल्गुनीनकृतेजातस्य अश्विनीनाम्न्याः कृत्तिकानकृतेजाताजाः लक्ष्मीनायकनाम्न्याः रोहिणीनकृतेजाताजाः किरणकुलशेट्टिनामधेयस्य पुष्यानकृतेजातस्य विघ्नेश शर्मणः विशाखानकृतेजातस्य गीतागौडनाम्न्याः अश्विनीनकृतेजाताजाः उमेश नामधेयस्य कृत्तिकानकृतेजातस्य अनिल पंचपकल्याणीनाम्न्याः चित्तानकृतेजाताजाः उषानाम्न्याः कृत्तिकानकृतेजाताजाः रक्षित नामधेयस्य पूर्वाभाद्रानकृतेजातस्य राजम्मगौडनाम्न्याः आर्द्रानकृतेजाताजाः ज्ञानवीनाम्न्याः आर्द्रानकृतेजाताजाः वीरण्णनामधेयस्य उत्तराभाद्रानकृतेजातस्य सुधानाम्न्याः शतविशानकृतेजाताजाः हितानाम्न्याः अश्लेषानकृतेजाताजाः जगदीश नामधेयस्य उत्तराषाढानकृतेजातस्य मुत्तुराजनामधेयस्य मूलानकृतेजातस्य प्रसाद नामधेयस्य विशाखानकृतेजातस्य चेतन नामधेयस्य श्रीनकृतेजातस्य अजय नामधेयस्य परमसोरकृतेजातस्य शालिनी नाम्न्याः कृत्तिकानकृतेजाताजाः पूजा प्रवीण नामधेयस्य अस्तानकृतेजातस्य हेमलतानाम्न्याः अश्लेषानकृतेजाताजाः निरञ्जन नामधेयस्य रोहिणीनकृतेजातस्य सुप्रीत नामधेयस्य स्वाधीनकृतेजातस्य आयुष प्रसन्नकुमार नामधेयस्य कृत्तिकानकृतेजातस्य भवानी नाम्न्याः शतविशानकृतेजाताजाः शङ्करनामधेयस्य श्रवणानकृतेजातस्य वेदावतीनाम्न्याः वृषरानकृतेजाताजाः नैरा भोजम्मा नाम्न्याः उत्तराषाढानकृतेजाताजाः पुनीतनामधेयस्य पुष्यानकृतेजातस्य सहनानाम्न्याः शतविशानकृतेजाताजाः नरसिंहय अनुराधानकृतेजाताजाः जातस्य हनुमन्तकुलकर्णिनामधेयस्य श्रवणानकृतेजातस्य शान्तकुमार पाटील नामधेयस्य श्रवणानकृतेजातस्य मंजुनाथनामधेयस्य रुद्रानकृतेजातस्य शरणबसप्प निंगप्प नामधेयस्य
रेवती नक्षत्रेणातस्य वसन्तकेनामधेयस्य रोहिणी नक्षत्रेणातस्य मञ्जुनाथनामधेयस्य मघा नक्षत्रेणातस्य लक्ष्मीनाम्न्याः पुराभाद्रा नक्षत्रेणातायाः चन्द्रकान्तदेशपाण्डेनामधेयस्य अश्विनी नक्षत्रेणातस्य किरणनामधेयस्य मृगशिरा नक्षत्रेणातस्य सुधानाम्न्याः शतभिषा नक्षत्रेणातायाः नागरत्नानाम्न्याः रत्ना नक्षत्रेणातायाः अभिषेकनामधेयस्य पुष्या नक्षत्रेणातस्य सवितानाम्न्याः मूला नक्षत्रेणातायाः श्रेयन्नामधेयस्य श्रवणा नक्षत्रेणातस्य मञ्जुलानाम्न्याः मघा नक्षत्रेणातायाः विश्वनाथ गणेशनायकनामधेयस्य रोहिणी नक्षत्रेणातस्य जुगल कविता नाम्न्याः कृत्तिका नक्षत्रेणातायाः मनोहर नामधेयस्य पुष्या नक्षत्रेणातस्य निखिल नामधेयस्य अनुराधा नक्षत्रेणातस्य जयप्रकाश नामधेयस्य उत्तराभाद्रा नक्षत्रेणातस्य परिमला नाम्न्याः अनुराधा नक्षत्रेणातायाः कुशालप्प नामधेयस्य प्रोसो नक्षत्रेणातस्य वेङ्कप्प लक्ष्मव कौजलगिनामधेयस्य अश्विनी नक्षत्रेणातस्य शिवकुमार नामधेयस्य सुधाकर नामधेयस्य रत्ना नाम्न्याः रोहिणी नक्षत्रेणातायाः स्वस्तिक नामधेयस्य मघा नक्षत्रेणातस्य गुणपाल नामधेयस्य धनिष्ठा नक्षत्रेणातस्य शरत्राव नामधेयस्य भरणी नक्षत्रेणातस्य कलावती नाम्न्याः स्वाति नक्षत्रेणातायाः लक्ष्मी नाम्न्याः पुष्या नक्षत्रेणातायाः चन्दन दुपारे नामधेयस्य उत्तराषाढा पूर्वाषाढा नक्षत्रेणातस्य श्वेता नाम्न्याः पुष्या नक्षत्रेणातायाः शंकर नामधेयस्य प्रोसो नक्षत्रेणातस्य कार्तिक कुमार नामधेयस्य कैलाश नामधेयस्य कैलाश कुमार नामधेयस्य आर्द्रा नक्षत्रेणातस्य कीर्त्य अवंती नाम्न्याः विशाखा नक्षत्रेणातस्य पुरुषोत्तम कर्कर नामधेयस्य चित्ता नक्षत्रेणातस्य अनुषा नाम्न्याः पूर्वा फल्गुनी नक्षत्रेणातस्य आराधना शेट्टी नाम्न्याः उत्तराषाढा नक्षत्रेणातायाः मंजुनाथ नामधेयस्य मघा नक्षत्रेणातस्य लता नाम्न्याः लक्ष्मी नक्षत्रेणातायाः शंकरय्य चिक्कमठ नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य समर्थ नामधेयस्य विशाखा नक्षत्रेणातस्य मधुसूदन नामधेयस्य अश्विनी नक्षत्रेणातस्य रमेश नामधेयस्य चित्ता नक्षत्रेणातस्य श्रीदेवी नाम्न्याः विशाखा नक्षत्रेणातायाः रवि नामधेयस्य रोहिणी नक्षत्रेणातस्य सिद्धू नाम्न्याः धनिष्ठा नक्षत्रेणातस्य गिरिजा मंजुला नाम्न्याः मघा नक्षत्रेणातायाः यशस्विनी नाम्न्याः अनुराधा नक्षत्रेणातायाः महादेव नामधेयस्य श्रेष्ठा नक्षत्रेणातस्य दिनेश नामधेयस्य पुराभाद्रा नक्षत्रेणातस्य तिप्पेरुद्र नामधेयस्य स्वाति नक्षत्रेणातस्य सचिन नामधेयस्य अश्विनी नक्षत्रेणातस्य गुरुबसय्य अडवय्य हिरेमठ नामधेयस्य धनिष्ठा नक्षत्रेणातस्य नित्यकल्याणी नाम्न्याः कृत्तिका नक्षत्रेणातायाः मूर्ति नामधेयस्य स्वाति नक्षत्रेणातस्य राघवेन्द्र नामधेयस्य स्वाति नक्षत्रेणातस्य रेखा नाम्न्याः चित्ता नक्षत्रेणातायाः सुब्रह्मण्य पूजारी नामधेयस्य शतभिषा नक्षत्रेणातस्य महेश नामधेयस्य मघा नक्षत्रेणातस्य परमेश्वर हेगडे नामधेयस्य कृत्तिका नक्षत्रेणातस्य कुमारस्वामी नामधेयस्य आर्द्रा नक्षत्रेणातस्य किंपराज नामधेयस्य पुनसो नक्षत्रेणातस्य कृष्णगौड नामधेयस्य स्वाति नक्षत्रेणातस्य नवीन कुमार नामधेयस्य अनुराधा नक्षत्रेणातस्य शान्तय्य नामधेयस्य पूर्वा फल्गुनी नक्षत्रेणातस्य किरण नामधेयस्य धनिष्ठा नक्षत्रेणातस्य आरुषि मुंडाज नामधेयस्य नाम्न्याः मूला नक्षत्रेणातायाः उमादेवी नाम्न्याः रोहिणी नक्षत्रेणातायाः नागेश नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य सुचित कुमार नामधेयस्य पुष्या नक्षत्रेणातस्य विनय कुमार रवीन्द्र पाटील नामधेयस्य भरणी नक्षत्रेणातस्य नलिनी नाम्न्याः अनुराधा नक्षत्रेणातायाः देवराज नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य आनंद नामधेयस्य मूला नक्षत्रेणातस्य गजानन सीता रामनायक नामधेयस्य धनिष्ठा नक्षत्रेणातस्य अजित कुमार तमगुंदर नामधेयस्य कृत्तिका नक्षत्रेणातस्य राजशेखर राव नामधेयस्य वृषणा नक्षत्रेणातस्य हेमंत कुमार नामधेयस्य पुष्या नक्षत्रेणातस्य रमेश नामधेयस्य हस्ता नक्षत्रेणातस्य हनुमन्तप्प नामधेयस्य प्रोसो नक्षत्रेणातस्य अजय नामधेयस्य प्रोसो नक्षत्रेणातस्य श्रीमती सूक्ष्मा पूंजा नाम्न्याः पुष्या नक्षत्रेणातायाः होन्नेस्ट नामधेयस्य अश्लेषा नक्षत्रेणातस्य सुमंत उडुपी नामधेयस्य रोहिणी नक्षत्रेणातस्य भाग्यश्री नाम्न्याः पूर्वाषाढा नक्षत्रेणातायाः मंजुनाथ शेखरप्प हडपद नामधेयस्य अश्विनी नक्षत्रेणातस्य महादेव नामधेयस्य मघा नक्षत्रेणातस्य कांतराज नामधेयस्य धनिष्ठा नक्षत्रेणातस्य ललित गौड नामधेयस्य भरणी नक्षत्रेणातस्य राजशेखर हिरेमठ नामधेयस्य चित्ता नक्षत्रेणातस्य उमेश पूजारी नामधेयस्य श्रेष्ठा नक्षत्रेणातस्य आश्ले नाम्न्याः उत्तराभाद्रा नक्षत्रेणातायाः वेंकटेश नामधेयस्य पूर्वा फल्गुनी नक्षत्रेणातस्य उमेश नामधेयस्य कृत्तिका नक्षत्रेणातस्य शिवानंद कामत नामधेयस्य रोहिणी नक्षत्रेणातस्य उमेश नामधेयस्य वीरण्य पूजारी नाम्न्याः ज्येष्ठा नक्षत्रेणातस्य अजित शेट्टी नामधेयस्य पूर्वाषाढा नक्षत्रेणातस्य सतीश नामधेयस्य पुरोसो नक्षत्रेणातस्य पवन कुमार नामधेयस्य मघा नक्षत्रेणातस्य गणेश भारती नायक नामधेयस्य धनिष्ठा नक्षत्रेणातस्य नागराज शेट्टी नामधेयस्य चित्ता नक्षत्रेणातस्य प्रतिभा नाम्न्याः हस्ता नक्षत्रेणातायाः सत्या नाम्न्याः श्रवणा नक्षत्रेणातस्य कीर्तन गौड नामधेयस्य
आर्द्रानकृत्यजातस्य विशालाक्षी नाम्न्याः स्वातिनकृत्यजातायाः जयलक्ष्मीनाम्न्याः उत्तराषाढानकृत्यजातायाः रामचरणनामधेयस्य रोहिणीनकृत्यजातस्य रमेशमासगिनामधेयस्य स्वातिनक्षत्रजातस्य अक्षयनामधेयस्य धनिष्ठानकृत्यजातस्य धनञ्जयनामधेयस्य पूर्वाफल्गुनीनक्षत्रजातस्य लतानाम्न्याः भरणीनक्षत्रजातायाः कृष्णकुमारनामधेयस्य श्रीनक्षत्रजातस्य प्रवीणराजनामधेयस्य स्थानकृत्यजातस्य अक्षता रावणनामधेयस्य शतभिषानकृत्यजातस्य सतीशनामधेयस्य स्वातिनक्षत्रजातस्य पुट्टस्वामीनामधेयस्य अश्लेषानकृत्यजातस्य मंजुनाथनामधेयस्य वघानकृत्यजातस्य वीरभद्रगौडनामधेयस्य रोहिणीनक्षत्रजातस्य महादेव भीमप्प हडपदनामधेयस्य मघानकृत्यजातस्य गुरुराय दत्तात्रेय रायकर नामधेयस्य ज्येष्ठानकृत्यजातस्य अक्षतानाम्न्याः वृषरानकृत्यजातायाः किरण मुळगुन्दभट्टनामधेयस्य मघानकृत्यजातस्य बसवराज अंगडिनामधेयस्य रोहिणीनक्षत्रजातस्य तिलकराज ज्ञानेश नामधेयस्य आर्द्रानकृत्यजातस्य राघवेन्द्रनामधेयस्य रोहिणीनक्षत्रजातस्य नवीननामधेयस्य उत्तराफल्गुनीनक्षत्रजातस्य शङ्करनामधेयस्य कृत्तिकानकृत्यजातस्य दर्शननामधेयस्य उत्तराभाद्रानकृत्यजातस्य कौस्तुभानामधेयस्य ज्येष्ठानकृत्यजातस्य मारुतीनामधेयस्य श्रीनक्षत्रजातस्य प्रकाशनामधेयस्य उत्तराफल्गुनीनक्षत्रजातस्य रङ्गरामय्यनामधेयस्य उत्तराभाद्रानकृत्यजातस्य लिङ्गराजनामधेयस्य भरणीनक्षत्रजातस्य सुदर्शननामधेयस्य श्रीनक्षत्रजातस्य ज्ञाननवी गौडनामधेयस्य आर्द्रानकृत्यजातस्य आनन्दकुमारनामधेयस्य मघानकृत्यजातस्य मुरुगेशनामधेयस्य श्रवणानकृत्यजातस्य रमेशनामधेयस्य चित्तानकृत्यजातस्य अनिलकुमार वीराधारनामधेयस्य श्रीनक्षत्रजातस्य जगन्नाथपुराभाद्रानकृत्यजातस्य मारुति नामधेयस्य रोहिणीनक्षत्रजातस्य कमलाक्ष मृगशिरानकृत्यजातस्य चन्दन्नामधेयस्य रेवतीनक्षत्रजातस्य मंजुनाथनामधेयस्य पुराषाढानकृत्यजातस्य मनोजनामधेयस्य पुष्यानकृत्यजातस्य ईरण्णनन्दिकोल नामधेयस्य रोहिणीनक्षत्रजातस्य नेत्रावतीनाम्न्याः चित्तानकृत्यजातायाः काञ्चना बिराधरनामधेयस्य स्वातिनक्षत्रजातस्य हरीश कुमार नामधेयस्य पुनसोनकृत्यजातस्य नितिन नामधेयस्य अनुराधानकृत्यजातस्य रत्नानाम्न्याः धनिष्ठानकृत्यजातायाः सुप्रीत कुमार रामप्प एणगिनामधेयस्य पूर्वाफल्गुनीनक्षत्रजातस्य पूर्वजनामधेयस्य उत्तराफल्गुनीनक्षत्रजातस्य रुद्रेशनामधेयस्य स्वातिनक्षत्रजातस्य नागा नमितामयीनाम्न्याः ज्येष्ठानकृत्यजातायाः रुद्रेशनामधेयस्य स्वातिनक्षत्रजातस्य विश्वाराध्य बसलिङ्गप्प गुणमुखिनामधेयस्य रेवतीनक्षत्रजातस्य लिङ्गरेड्डिनामधेयस्य अश्विनकृत्यजातस्य पुरुषोत्तमनामधेयस्य स्नानकृत्यजातस्य हेमन्तकुमारनामधेयस्य पुष्यानकृत्यजातस्य साईकिरणनामधेयस्य उत्तराभाद्रानकृत्यजातस्य वीरभद्रस्वामिनामधेयस्य श्रवणानकृत्यजातस्य बसवराज बणकारनामधेयस्य वृषरानकृत्यजातस्य किरणशेट्टिनामधेयस्य मूलानकृत्यजातस्य मंजुनाथनामधेयस्य मघानकृत्यजातस्य रामचन्द्रनामधेयस्य स्वातिनक्षत्रजातस्य प्रभाकरनामधेयस्य उत्तराफल्गुनीनक्षत्रजातस्य सोमावतीनाम्न्याः श्वेतानाम्न्याः पूर्वाभाद्रानकृत्यजातस्य शिल्वराजनामधेयस्य चित्तानकृत्यजातस्य सुप्रीतनामधेयस्य शतभिषानकृत्यजातस्य शुद्धिमूर्तिनामधेयस्य श्रवणानकृत्यजातस्य ललिता गाणिगेर्नामधेयस्य स्थानकृत्यजातस्य विट्टलनामधेयस्य उत्तराफल्गुनीनक्षत्रजातस्य भरत गोविंद देशभण्डारिनामधेयस्य मूलानकृत्यजातस्य कुलेन्द्रराव सिन्धे नामधेयस्य आर्द्रानकृत्यजातस्य प्रवीण कुमार नामधेयस्य श्रवणानकृत्यजातस्य रामचंद्र नामधेयस्य श्रवणानकृत्यजातस्य गौरीशंकर नामधेयस्य भरणीनकृत्यजातस्य फौजियानाम्न्याः उत्तराभाद्रानकृत्यजातायाः सुमानाम्न्याः पुराभाद्रानकृत्यजातायाः अन्नपूर्णा विनायकप्रभुनाम्न्याः स्वातिनकृत्यजातायाः हर्षितानाम्न्याः पुरोसोनकृत्यजातायाः रुद्रेशनामधेयस्य विशाखानकृत्यजातस्य पवित्रा यङ्करेड्डिनामधेयस्य अश्विनकृत्यजातस्य शरणय्य हिरेमठनामधेयस्य उत्तराषाढानकृत्यजातस्य शशिधरनामधेयस्य मृगशिरानकृत्यजातस्य सन्तोषनामधेयस्य शतभिषानकृत्यजातस्य अर्चनानाम्न्याः आश्लेषानकृत्यजातायाः राघवेन्द्रनामधेयस्य ज्येष्ठानकृत्यजातस्य पूर्णिमा निर्यनामधेयस्य रोहिणीनक्षत्रजातस्य ममतानाम्न्याः मघानकृत्यजातायाः बसवराज कोविनामधेयस्य रोहिणीनक्षत्रजातस्य मारुति यत्तिनहल्लिनामधेयस्य मघानकृत्यजातस्य रेखानाम्न्याः चित्तानकृत्यजातायाः मीनाक्षीनाम्न्याः मघानकृत्यजातायाः महालिङ्गेगौडनामधेयस्य मघानकृत्यजातस्य शिवानन्द अप्पासी जरालिनामधेयस्य ज्येष्ठानकृत्यजातस्य सविता शेट्टीनामधेयनाम्न्याः मघानकृत्यजातायाः चन्द्रकलानाम्न्याः रेवतीनकृत्यजातायाः शशिकलानाम्न्याः भरणीनकृत्यजातायाः नन्दीशनामधेयस्य विशाखानकृत्यजातस्य सुधापुट्टस्वामिनाम्न्याः शतभिषानकृत्यजातायाः अम्बादास भीमाशभजन्त्रीनामधेयस्य कृतिकानकृत्यजातस्य वीरप्प
याचलगारनामधेयस्य पुनसोर्कृतेजातस्य रविनामधेयस्य वृणीनकृतेजातस्य दर्शननामधेयस्य स्वाधीनकृतेजातस्य मोहनकुमारनामधेयस्य पूराफल्गुनीनक्षत्रेजातस्य कान्तेश उत्पारनामधेयस्य बृहदानकृतेजातस्य महेशनामधेयस्य वघारकृतेजातस्य पल्लवीनाम्न्याः दृष्टानकृतेजाताजाः अरसूर्नामधेयस्य मूलानकृतेजातस्य नितिन्नामधेयस्य अनुराधानकृतेजातस्य रविकिरणनामधेयस्य चित्तानकृतेजातस्य वीरभद्रय्यनामधेयस्य रोहिणकृतेजातस्य कार्तिककुमार कुम्भारनामधेयस्य चित्तानकृतेजातस्य मधुनामधेयनाम्न्याः मघानकृतेजातायाः रविकुमारनामधेयस्य चित्तानकृतेजातस्य चौडराजनामधेयस्य चित्तानकृतेजातस्य महान्तेशनामधेयस्य मूलानकृतेजातस्य एपाक्षीनाम्न्याः वृणीनकृतेजातायाः जीवननामधेयस्य वृणीनकृतेजातस्य सिद्धूनाम्न्याः नामधेयस्य पुनर्सोनकृतेजातस्य नरसिंहरावनामधेयस्य अश्विनकृतेजातस्य वेङ्कटगिरिनामधेयस्य ज्येष्ठानकृतेजातस्य विवेकानन्दहसोर्नामधेयस्य मृगशरानकृतेजातस्य गायत्रीनाम्न्याः धनिष्ठानकृतेजातायाः नेत्रावतीनाम्न्याः रुणाधानकृतेजातायाः चन्द्रशेखरनामधेयस्य रेवतीनकृतेजातस्य सुनीतानाम्न्याः पुनसोनकृतेजातायाः गीतानाम्न्याः धनिष्ठानकृतेजातायाः जगन्नाथनामधेयस्य उत्तराषाढानकृतेजातस्य मदन्नामधेयस्य मघानकृतेजातस्य खाजप्पा नाटिकारनामधेयस्य पुष्यानकृतेजातस्य कृष्णप्रसादनामधेयस्य मघानकृतेजातस्य रोहन् दानिगोण्डनामधेयस्य ज्येष्ठानकृतेजातस्य मधुनाम्न्याः मघानकृतेजातायाः डिम्पल् गौडनामधेयस्य आश्लेषानकृतेजातस्य मंजुनाथ अंगडिनामधेयस्य पुराभाद्रानकृतेजातस्य रविकुमारनामधेयस्य दानकृतेजातस्य नवीन कुमारनामधेयस्य पुष्यानकृतेजातस्य मयूक् ब्रह्मणेनामधेयस्य पुराभाद्रानकृतेजातस्य ज्ञानशेट्टिनामधेयस्य धनिष्ठानकृतेजातस्य लक्ष्मी शिवकुमारनामधेयस्य पुष्यानकृतेजातस्य ऐश्वर्या शिवानन्ददुड्डमणिनामधेयस्य उत्तराभाद्रानकृतेजातस्य सन्दीपनामधेयस्य शतविशानकृतेजातस्य सदाशिवसंगमेश शिवयोगिनामधेयस्य मूलानकृतेजातस्य तरुण शिवरामनामधेयस्य स्वातिर्कृतेजातस्य सुरेशनामधेयस्य शतविशानकृतेजातस्य नागराज रेवण्णय्य चिक्कमठनामधेयस्य अश्विनकृतेजातस्य मधुसूदननामधेयस्य मघानकृतेजातस्य प्रमोदनामधेयस्य श्लेषानकृतेजातस्य सौम्यानाम्न्याः पुराषाढानकृतेजातस्य सुरेशकुमारनामधेयस्य शतविशानकृतेजातस्य जिषा नाम्न्याः उत्तराषाढानकृतेजातायाः ममदानाम्न्याः मघानकृतेजातायाः आराध्यरावनामधेयस्य अनुराधानकृतेजातस्य हेमचन्द्रनामधेयस्य पुष्यानकृतेजातस्य श्रीशैलमल्लप्प अपकारिनामधेयस्य अनुराधानकृतेजातस्य उत्तराषाढानकृतेजातस्य मंजुनाथनामधेयस्य रोहिणीनकृतेजातस्य रक्षितनामधेयस्य स्वातिनकृतेजातस्य गंगाधरनामधेयस्य श्रीनकृतेजातस्य चिरन्तनामधेयस्य श्रीनकृतेजातस्य गजानन नायकनामधेयस्य रोहिणीनकृतेजातस्य पुन्नप्पनामधेयस्य पुरुषोर्कृतेजातस्य मोहननामधेयस्य पुराभृगुनीनकृतेजातस्य संतोष रामचंद्र देशपाण्डेनामधेयस्य धनिष्ठानकृतेजातस्य धीरेन्द्रनामधेयस्य पुराभाद्रानकृतेजातस्य अरुणनामधेयस्य स्वातिनकृतेजातस्य हरीशनामधेयस्य कृत्तिकानकृतेजातस्य अशोकनामधेयस्य श्रीनकृतेजातस्य गायत्रीनाम्न्याः पूर्वाषाढानकृतेजातायाः ऋषभचन्द्रनामधेयस्य चित्तानकृतेजातस्य सनत् आचार्यनामधेयस्य शतविशानकृतेजातस्य शान्तराजनामधेयस्य श्रवणानकृतेजातस्य सिद्धप्पनामधेयस्य क्लेशानकृतेजातस्य सुगय्यनामधेयस्य आर्द्रानकृतेजातस्य गिरीशनामधेयस्य धनिष्ठानकृतेजातस्य जयन्तनामधेयस्य उत्तराभृगुनीनकृतेजातस्य विशालाक्षीनाम्न्याः रोहिणीनक्षत्रेजातायाः सुनीतानाम्न्याः मघानकृतेजातायाः सुमाशङ्कराचार्यनामधेयस्य शतविशानकृतेजातस्य भोजे गौडनामधेयस्य स्वाधीनकृतेजातस्य पल्लवीनाम्न्याः पुनसोनकृतेजातायाः शिवकुमारनामधेयस्य श्रवणानकृतेजातस्य सुनीलनामधेयस्य आर्द्रानकृतेजातस्य हंसवेडीनाम्न्याः पुनसोनकृतेजातायाः हेमन्तनामधेयस्य पुष्यानकृतेजातस्य विनायकनामधेयस्य स्वाधीनकृतेजातस्य सुमङ्गलानाम्न्याः उत्तराफल्गुनीनकृतेजातायाः हरीशनामधेयस्य कृत्तिकानकृतेजातस्य श्रीनाथनामधेयस्य चित्तानकृतेजातस्य लिङ्गगौड मालिपाटीलनामधेयस्य रणीनकृतेजातस्य गौरीशनायकनामधेयस्य शतविशानकृतेजातस्य रेवण्णस्दिकानाम्न्याः स्वातिनक्षत्रेजातस्य कुमारनामधेयस्य आर्द्रानकृतेजातस्य मञ्जुपाटीलनामधेयस्य रोहिणीनकृतेजातस्य दीपक आचार्यनामधेयस्य पूर्वाभाद्रानकृतेजातस्य श्रीनिवासनामधेयस्य मघानकृतेजातस्य मल्लिकार्जुन हिरेमठनामधेयस्य धरणीनकृतेजातस्य रमेशनामधेयस्य स्वाधीनकृतेजातस्य विशालाक्षीनाम्न्याः रोहिणीनकृतेजातायाः सुचित्रानाम्न्याः वृणीनकृतेजातायाः प्रशांत कुमार नामधेयस्य आर्द्रानकृतेजातस्य धनिशिखानाम्न्याः
उत्तराषाढानक्षत्रे जातस्य मंजुनाथ मंजनायकनामधेयस्य मघानक्षत्रे जातस्य मधुसूदननामधेयस्य मघानक्षत्रे जातस्य रंजनीनाम याः चित्तानक्षत्रे जातस्य हरीशनामधेयस्य विशाखानक्षत्रे जातस्य आनन्दकुडचिनामधेयस्य श्रवणानक्षत्रे जातस्य अभिषेकनामधेयस्य कृत्तिकानक्षत्रे जातस्य निश्चयनामधेयस्य अनुराधानक्षत्रे जातस्य इन्दूनाम्याः मूलानक्षत्रे जातायाः हरीशकुमारनामधेयस्य पुष्यानक्षत्रे जातस्य गायत्रीनाम्याः दरिष्टानक्षत्रे जातायाः शोभानाम्याः श्रवणानक्षत्रे जातायाः चन्द्रकान्तनामधेयस्य रेवतीनक्षत्रे जातस्य सुदर्शननामधेयस्य श्लेषानक्षत्रे जातस्य नागेशनामधेयस्य अनुराधानक्षत्रे जातस्य दीपशरणनामधेयस्य रेवतीनक्षत्रे जातस्य कृष्णवेणीनाम्याः ज्येष्ठानक्षत्रे जातायाः रवीन्द्रकुमारनामधेयस्य चित्तानक्षत्रे जातस्य मंजुनाथनामधेयस्य स्वातिनक्षत्रे जातस्य विनायक हेगडेनामधेयस्य हस्तानक्षत्रे जातस्य निखिल नामधेयस्य अनुराधानक्षत्रे जातस्य कमलेश नामधेयस्य मृषरानक्षत्रे जातस्य विकास नामधेयस्य मूलानक्षत्रे जातस्य मुनि नारायणप्प नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य चैत्रा आराध्यनामधेयस्य नाम्याः देवतीनक्षत्रे जातायाः बलवन्तराव नामधेयस्य मूलानक्षत्रे जातस्य कुमार नामधेयस्य विशाखानक्षत्रे जातस्य सोमशेखराराध्यनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य किरण कुमार नामधेयस्य मृषरानक्षत्रे जातस्य पावना आकाश नामधेयस्य नाम्याः उत्तराषाढानक्षत्रे जातायाः ऋत्विका अनिल नाम्याः स्वातिनक्षत्रे जातायाः सरिधा महाबलेश्वराम्याः अर्द्रानक्षत्रे जातस्य मोहन जोशी नामधेयस्य मघानक्षत्रे जातस्य श्रीधर नामधेयस्य मूलानक्षत्रे जातस्य इल्ला नजरत नामधेयस्य विशाखानक्षत्रे जातस्य शाम्भवी चंद्रु अंबिका नामधेयस्य श्रवणानक्षत्रे जातस्य चंद्रशेखर नामधेयस्य रेवतीनक्षत्रे जातस्य किरण नामधेयस्य मूलानक्षत्रे जातस्य विश्वनाथ शेट्टी नामधेयस्य रोहिणीनक्षत्रे जातस्य श्वेता नाम्याः हस्तानक्षत्रे जातायाः गौतम नामधेयस्य प्रोसोनक्षत्रे जातस्य गुरुराज नामधेयस्य दृष्टानक्षत्रे जातस्य जगदीश गौड नामधेयस्य बुधाभाद्रानक्षत्रे जातस्य नागराज वर्णेकर नामधेयस्य हस्तानक्षत्रे जातस्य यशवन्तकुमार नामधेयस्य मूलानक्षत्रे जातस्य किरण कोट्रेशप्प गौरीहल्ली नामधेयस्य रोहिणीनक्षत्रे जातस्य पंकजकुमार नामधेयस्य उत्तराभृगुनीनक्षत्रे जातस्य लिंगराज नामधेयस्य वृणीनक्षत्रे जातस्य वाणिश्री शेट्टी नामधेयनाम्याः हस्तानक्षत्रे जातायाः ज्योति मुरुगुंड नाम्याः विशाखानक्षत्रे जातायाः शिवशंकर नामधेयस्य हस्तानक्षत्रे जातस्य सविता नाम्याः सविता मेघुंडी नाम्याः ज्येष्ठानक्षत्रे जातायाः लतेश नामधेयस्य शून्यनक्षत्रे जातस्य युवराज नामधेयस्य उत्तराषाढानक्षत्रे जातस्य मंजुला नाम्याः प्रोसोनक्षत्रे जातायाः शोभा नाम्याः आश्लेषानक्षत्रे जातायाः रविचंद्र नामधेयस्य आर्द्रानक्षत्रे जातस्य रंजिता नाम्याः अनुराधानक्षत्रे जातायाः पुनीत नामधेयस्य हस्तानक्षत्रे जातस्य निखिल श्रीनिवास नामधेयस्य अनुराधानक्षत्रे जातस्य विद्या हिरेमठ नाम्याः रोहिणीनक्षत्रे जातायाः गणेश मेष्ठ नामधेयस्य हस्तानक्षत्रे जातस्य भार्गव प्रसन्न नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य गजन कृष्ण आचार्य नामधेयस्य धनिष्ठानक्षत्रे जातस्य प्रतीक्षा नाम्याः पूर्वाभाद्रानक्षत्रे जातायाः सुनील कुमार नामधेयस्य अश्विनक्षत्रे जातस्य संतोष अनिल नामधेयस्य रोहिणीनक्षत्रे जातस्य संतोष रामपुरद नामधेयस्य ज्येष्ठानक्षत्रे जातस्य मोहन कुमार नामधेयस्य मूलानक्षत्रे जातस्य वेंकटरमण शर्मणः पूर्वाभृगुनीनक्षत्रे जातस्य महेश नामधेयस्य मृषरानक्षत्रे जातस्य श्रीनिवासमूर्ति नामधेयस्य मूलानक्षत्रे जातस्य शकुन्तला कृष्ण नामधेयस्य धरणीनक्षत्रे जातस्य गजेन्द्र नामधेयस्य धनिष्ठानक्षत्रे जातस्य महांतेश नामधेयस्य मघानक्षत्रे जातस्य शिवकुमार नामधेयस्य श्रीनक्षत्रे जातस्य दीपक प्रकाश शेट्टी नामधेयस्य मूलानक्षत्रे जातस्य हरिनाथ रेड्डी नामधेयस्य मूलानक्षत्रे जातस्य पुष्यानक्षत्रे जातस्य तिप्पेस्वामी नामधेयस्य मघानक्षत्रे जातस्य महादेव बसरगी नामधेयस्य श्रवणानक्षत्रे जातस्य राजेश आचार्य नामधेयस्य मघानक्षत्रे जातस्य श्रीराम नामधेयस्य शत्रुषानक्षत्रे जातस्य सुधन्वा जोइस नामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य सचिन नामधेयस्य श्रीनक्षत्रे जातस्य विशाल नामधेयस्य कृत्तिकानक्षत्रे जातस्य निर्मला नाम्याः आर्द्रानक्षत्रे जातायाः लोहित नामधेयस्य वृणीनक्षत्रे जातस्य सुगेश नामधेयस्य शत्रुषानक्षत्रे जातस्य प्रवीण नामधेयस्य वृणीनक्षत्रे जातस्य कार्तिक नामधेयस्य रोहिणीनक्षत्रे जातस्य शिल्पा नाम्याः मघानक्षत्रे जातायाः गुरुलिंगय्य नामधेयस्य प्रोसोनक्षत्रे जातस्य महेश गौड नामधेयस्य वृणीनक्षत्रे जातस्य मनोज सोमप्प अंगडी नामधेयस्य कृत्तिकानक्षत्रे जातस्य लिंगराज नामधेयस्य वृणीनक्षत्रे जातस्य श्रीनिधि नाम्याः अश्लेषानक्षत्रे जातायाः अनुराधा नाम्याः अनुराधानक्षत्रे जातायाः प्रियांका अन्नप्पा नाविका नामधेयस्य नाम्याः उत्तराभृगुनीनक्षत्रे जातायाः प्रवीण कुमार नामधेयस्य उत्तराषाढानक्षत्रे जातस्य यशवंत नामधेयस्य मूलानक्षत्रे जातस्य सुनीता
सुनीता नाम्याः शतभिषानक्तेजातायाः सरस्वती बेट्टम्पाडिनामधेयस्य शतभिषानक्तेजातस्य मञ्जुनाथडम्बलनामधेयस्य मघानक्तेजातस्य मञ्जुनाथनामधेयस्य ज्येष्ठानक्तेजातस्य विपिन् नामधेयस्य रोहिणीनक्तेजातस्य नागेश कुमार नामधेयस्य नागेश केम्मार नामधेयस्य अनुराधानक्तेजातस्य गुरुमूर्ति नामधेयस्य निष्ठानक्तेजातस्य हरीश नामधेयस्य स्नेहनक्तेजातस्य हेमंत कुमार नामधेयस्य पुष्यानक्तेजातस्य कविता नाम्याः पुनर्सोनक्तेजातायाः वनजाक्षी श्रीनिवास नामधेयस्य रोहिणीनक्तेजातस्य प्रभुरंजन नामधेयस्य प्रभंजन नामधेयस्य मुरानक्तेजातस्य श्रेयस नामधेयस्य भेन्द्रे नामधेयस्य उत्तराषाढनक्तेजातस्य पुनीत नामधेयस्य स्थानक्तेजातस्य सौम्या नाम्याः विशाखानक्तेजातायाः शिवकुमार नामधेयस्य उत्तराभाद्रानक्तेजातस्य अर्जुन अल्लप्पकोडि नामधेयस्य षडानक्तेजातस्य वेदांत विनायक नामधेयस्य ऋषिरानक्तेजातस्य प्रज्वल नामधेयस्य उत्तराषाढनक्तेजातस्य प्रवीण नामधेयस्य गुणानक्तेजातस्य समीर कुमार नामधेयस्य अश्विनी नक्षत्रेजातस्य कृष्णमूर्ति नामधेयस्य उत्तराफल्गुनी नक्षत्रेजातस्य प्रभावती नाम्याः उत्तराफल्गुनी नक्षत्रेजातायाः मनोज श्री नामधेयस्य विशाखा नक्षत्रेजातस्य मंजुला नारायण शर्मणः अश्विनी नक्षत्रेजातस्य बसय्य हिरेमठ नामधेयस्य कृत्तिका नक्षत्रेजातस्य महानंद नामधेयस्य वृषरा नक्षत्रेजातस्य चेतन कुमार नामधेयस्य अश्विनी नक्षत्रेजातस्य सान्वी शेट्टी नाम्याः श्रवणा नक्षत्रेजातायाः सविता किरण नाम्याः नक्षत्रेजातायाः प्रवीण कुमार नामधेयस्य वाल्मीकि नामधेयस्य चित्ता नक्षत्रेजातस्य हेमलता अमृता नेहा रिवा अर्षद नामधेयस्य पुष्या नक्षत्रेजातस्य जयलक्ष्मी नाम्याः उत्तराषाढा नक्षत्रेजातायाः योगेश्वरन् नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य द्यावप्प करेकल नामधेयस्य अनुराधा नक्षत्रेजातस्य श्रीकान्त राजूर नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य मीनाक्षी नाम्याः मघानक्तेजातायाः वेंकटेश नामधेयस्य ज्येष्ठानक्तेजातस्य सविता नाम्याः शतभिषानक्तेजातायाः सुब्रह्मण्य नामधेयस्य उत्तराषाढनक्तेजातस्य हंसलता नाम्याः पुनर्सोनक्तेजातस्य रेखा संपत् नामधेयस्य स्वाधीनक्तेजातस्य अमृता नाम्याः मघानक्तेजातायाः लोहित देवरगुण्ड नामधेयस्य धरणीनक्तेजातस्य प्रिया मयिनी नाम्याः चित्तानक्तेजातायाः सुरेश नामधेयस्य वेंकटेशप्प नामधेयस्य रोहिणी नक्षत्रेजातस्य गणेश प्रसाद नामधेयस्य उत्तराफल्गुनी नक्षत्रेजातस्य सुकृत नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य धनुष नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य अनंत नामधेयस्य कृत्तिका नक्षत्रेजातस्य राजनारायण रेड्डी नामधेयस्य कृत्तिका नक्षत्रेजातस्य आनंद काडप्प मालि नामधेयस्य मृगशिरा नक्षत्रेजातस्य निशांत नामधेयस्य रुदाधा नक्षत्रेजातस्य शिवराज कुमार नामधेयस्य श्रवणा नक्षत्रेजातस्य काव्यश्री नाम्याः पुनर्सोनक्तेजातायाः सतीश कुमार नामधेयस्य शतभिषानक्तेजातस्य मुरलीधर नामधेयस्य मघानक्तेजातस्य राघवेन्द्र नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य राजशंकर नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य मुनिराज आशा भावना हन्विका नाम्याः मघानक्तेजातायाः वैभव नामधेयस्य कृत्तिका नक्षत्रेजातस्य गीता नाम्याः धनिष्ठा नक्षत्रेजातायाः नंदकुमार नामधेयस्य अनुराधा नक्षत्रेजातस्य रविकुमार नामधेयस्य चित्ता नक्षत्रेजातस्य नागेश बाबू नामधेयस्य अनुराधा नक्षत्रेजातस्य नागेन्द्र नामधेयस्य वृष्टिकराशोजातस्य पर्वित नामधेयस्य मेषराशोजातस्य अशोक नामधेयस्य मेषराशोजातस्य वलर्मति नामधेयस्य शुभनक्षत्रे शुभराशोजातस्य विनय नामधेयस्य धनुराशोजातस्य दिव्यानाम्याः मीनराशोजातायाः अरुणार्जुन नामधेयस्य कुंभराशोजातस्य दर्शन नामधेयस्य मीनराशोजातस्य धनलक्ष्मी नाम्याः धनुराशोजातस्य गौरव चक्रवर्ती नामधेयस्य मकरराशोजातस्य सुधाश्री नाम्याः श्रवणा नक्षत्रेजातायाः रवि नामधेयस्य सिंहराशोजातस्य युवराज युनय नामधेयस्य वृश्चिकराशोजातस्य धन्विका नाम्याः धनुराशोजातस्य कुमार नामधेयस्य मिथुनराशोजातस्य शिवलिंगम नाम्याः शुभनक्षत्रे शुभराशोजातस्य राकेश नामधेयस्य तुलाराशोजातस्य मंजुनाथ नामधेयस्य सिंहराशोजातस्य दीपश्री कुमार नामधेयस्य शुभनक्षत्रे शुभराशोजातस्य विनं सूर्य नामधेयस्य धनुराशोजातस्य शरत् नामधेयस्य कुंभराशोजातस्य
यल्लप्प सुल्लधनामधेयस्य धनुराशोदातस्य नितिन पूजारी नामधेयस्य कन्याराशोदातस्य यतीश नामधेयस्य वृश्चिकराशोदातस्य लता नाम्याः मेषराशोदाताजाः भविष् नामधेयस्य धनुराशोदातस्य हाविष् नामधेयस्य कर्काटकराशोदातस्य सतीश होसूर नामधेयस्य धनुराशोदातस्य पूवप्प नामधेयस्य कन्याराशोदातस्य मुत्तम नाम्याः सिंहराशोदाताजाः दिनेश नामधेयस्य कुम्भराशोदातस्य यश्मी नाम्याः वृश्चिकराशोदाताजाः मनोज नामधेयस्य सिंहराशोदातस्य प्रकाश गौडेकर नामधेयस्य मिथुनराशोदातस्य रूपा नाम्याः मीनराशोदाताजाः गोपीकुमार नामधेयस्य कुम्भराशोदातस्य लता नाम्याः कर्काटकराशोदाताजाः कुशी नाम्याः मेषराशोदाताजाः वंशी नामधेयस्य तुलाराशोदातस्य सविता नाम्याः शुभनक्षत्रे शुभराशोदातस्य कृष्णकुमारी नाम्याः तुलाराशोदाताजाः कांतिनी नाम्याः वृश्चिकराशोदाताजाः चांदिनी नाम्याः मेषराशोदाताजाः राजेश नामधेयस्य पी राजेश नामधेयस्य सिंहराशोदातस्य परिणिका नाम्याः सिंहराशोदाताजाः सिद्धार्थ शेट्टी नामधेयस्य शारदा शेट्टी नामधेयस्य कुम्भराशोदातस्य श्रीनिधि शेट्टी नामधेयस्य शुभनक्षत्रे शुभराशोदातस्य अरुन्धति शेट्टी नामधेयस्य मेषराशोदातस्य चंद्रशेखर नामधेयस्य तुलाराशोदातस्य मधु नाम्याः सिंहराशोदाताजाः स्वाति नाम्याः शुभनक्षत्रे शुभराशोदाताजाः ईरेन्द्र नामधेयस्य शुभनक्षत्रे शुभराशोदातस्य वन्दम्मा नाम्याः कर्काटकराशोदाताजाः तिरुमलेश्वर शर्मणः तुलाराशोदातस्य तनुश्री नाम्याः वृषनक्षत्रे शुभनक्षत्रे शुभराशोदाताजाः वर्णित नामधेयस्य शुभनक्षत्रे शुभराशोदातस्य जयराम नामधेयस्य वृषभराशोदातस्य शैलजा नागराज नामधेयस्य तुलाराशोदातस्य दीक्षा नाम्याः शुभनक्षत्रे शुभराशोदातस्य मधु पीजी नाम्याः कन्याराशोदाताजाः सुनंदा नाम्याः मेषराशोदाताजाः सेल्वमणि नाम्याः मेषराशोदाताजाः दीक्षा नाम्याः तुलाराशोदाताजाः रवि शेठ नामधेयस्य कन्याराशोदातस्य गजेन्द्र नामधेयस्य मकरराशोदातस्य शोभा नाम्याः सौरभ नामधेयस्य मिथुनराशोदातस्य सर्वेषां सहकुटुम्बस्य क्षेमस्थैर्यवीर्यभयाजुरारोग्यैश्वर्यावृद्ध्यर्थं धर्मार्थकाममोक्षाख्यचतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः काम क्रोध लोभ मोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्मात्यासुरापानस्वर्णस्तेज गुरुतल्पगण उद्भूतानां स्वरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यरूप्यपरुस्तेजशूद्रप्रेष्यत्व अन्त्यहीनसख्यसुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषणक्षेत्रहरणादि आततायित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परधारापहरण मांसादि निषिद्धभक्षण निमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकर्ण निमित्तानां महापातकानां अतिपातकानां उपपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानां अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्र प्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः
अतिशय फलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मंत्र तंत्र यंत्रौषध विषचूर्ण प्रयोग कृत्या जनित सकल उपद्रव शांत्यर्थम आध्यात्मिक आदिदैविक आदिभौतिक नव नवजनित तापत्रय निवृत्त्यर्थम गृहे वसदां विपदां चतुष्पदां च नीरोग्य शतायुष्यसिद्ध्यर्थम पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संवत्सवर्ध्यर्थम श्री बसवेश्वर क्षेत्रे सान्निध्या विवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थम श्री बसवेश्वरस्य पूर्णानुग्रह पूर्ण प्रसार सिद्ध्यर्थम श्री बसवेश्वर सन्निधौ अधिरुद्र महायाग महाप्रायश्चित्त मंगल शिवाराधनं कर्म करिष्ये शिव अक्षरकोटि जपयज्ञाराधनं कर्म करिष्ये। ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शंकराय मृत्युंजयाय श्रीमन्महादेवाय नमः। ओम इडादेवहोर्मनुर्युज्जनेर्बृहस्पतिरुक्थामदानिषकं सषद्विश्वे देवासु उक्तमाच पृथिवीमातर्मामाहिकं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो न वदन्तु। ओम शांति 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 हरि ओम।